अग्रे प्राक् कडारात् समासः। इदानीं समासविधिः। संज्ञासूत्रमिदम् अधिकारसूत्रम्। प्राक् कडारात् समासः। आकडारात् एका संज्ञा इति एकं सूत्रम् अनुवर्तमानमेव अस्ति। आकडारात् एका संज्ञा इति सूत्रम्। तत्र प्रथमाध्यायस्य चतुर्थपादस्य प्रथमं सूत्रं तत्। आकडारात् एका संज्ञा। तत्र कडाराः कर्मधारये इति सूत्रमस्ति। द्वितीयपादस्य द्वितीयाध्यायस्य द्वितीयपादस्य चरमं सूत्रम्, अन्तिमं सूत्रम्। कडाराः कर्मधारये इति। तावत्पर्यन्तम् एका एव संज्ञा गच्छति इति अस्ति नियमः। आकडारात् एका संज्ञा। नदीसंज्ञा अस्ति चेत् तर्हि तत्र घुसंज्ञा नास्ति। घुसंज्ञा अस्ति चेत् तर्हि तत्र नदीसंज्ञा नास्ति। पदसंज्ञा अस्ति चेत् तर्हि तत्र भसंज्ञा नास्ति। भसंज्ञा अस्ति चेत् तर्हि तत्र पदसंज्ञा नास्ति। एवं कृत्वा तत्र एका संज्ञा आगच्छति इति अस्ति। एवं वा? इदानीं सूत्रकारः तत्र संज्ञासमावेशं करोति। हा? इतः परं समासः इति अधिकारः। मध्ये मध्ये तत्पुरुषः, अव्ययीभावः, द्वन्द्वः इति सर्वं तत्र संज्ञां शास्ति। ताभिः सह अस्य समासः इत्यस्यापि इति संज्ञायाः अपि समावेशः स्यात् इति कृत्वा प्राक् कडारात् समासः इति अधिकारसूत्रं करोति पुनः। पश्यामः कथम् अभीप्सितम् अर्थं साधयति सूत्रकारः इति। प्राक् इति पदं कडारात् अव्ययमिदं। कडारात् इति पञ्चम्यन्तं पञ्चमी भक्त्यन्तम् एकवचनान्तं। समासः प्रथम एकवचनं। प्राक् नाम पूर्वं। कस्मात् पूर्वं? कडारात् पूर्वं। कडाराः कर्मधारये इत्यतस्मात् इति अस्मात् पूर्वं किं भवति? समासः इति संज्ञा भवति। समासः अनेकपदस्य एकपदी भवनं समासः। हम्म। अनेकपदस्य एकपदी भवनं समासः। अनेक कीदृशस्य पदस्य? समर्थस्य पदस्य एवं। परस्परम् अन्वितस्य। हम्म। एवं समर्थानां पदानाम् एकपदी भवनं समासः। केवलं अनेकानां पदानाम् एकपदी भवनं समासः न। समर्थानां पदानाम् एकपदी भवनं समासः। इदानीं सा चर्चा क्रियते। आकडारात् समासः इति वक्तव्यं खलु। किमर्थं प्राक्कडारात् समासः इति? किमर्थम् एतावान्? आङ् इत्यस्यापि प्रयोगः कर्तुं शक्यते खलु। यथा आकडारात् एका संज्ञा इत्यत्र आ इत्युक्ते तत्र मर्यादा अभिविधिः इति किमपि तत्र ज्ञातुं शक्यते खलु। तद्वत् अत्र आकडारात् समासः इत्येव कुर्यात्। किमर्थं? प्राक्कडारात् समासः इति प्राक् शब्दस्य प्रयोगः। केवलम् आ इति शब्दस्य प्रयोगे कृते पकारस्य, रेफस्य, ककारस्य च तत्र अध्यर्थमात्रा तत्र संकोचः कर्तुं शक्यते खलु। लाघवः भवति खलु केवलम् आकडारात् समासः इति वचनेन। किमर्थं प्राक् इति दीर्घतरं पाठं करोति सूत्रकारः इति चेत् तत्र वदति सूत्रकारः आकडारात् समासः इति आङ् इत्युपसर्गस्य पाठेन एव प्राक् इत्यर्थः सिद्धः। एवं चेदपि प्राक् कडारात् समासः इति प्राक् शब्दपाठः किमर्थः? कुतः इति चेत् आकडारादेका संज्ञा इति एकसंज्ञाधिकारे प्रकृतसूत्रस्य सत्त्वात् इदं सूत्रं कुत्र पठितम्? आकडारादेका संज्ञा इति एकसंज्ञाधिकारे पठितम्। अस्मिन्नपि सूत्रे तस्य सूत्रस्य सन्निवेशः अस्ति। अतः एकसंज्ञाधिकारे प्रकृतसूत्रस्य सत्त्वात् अग्रे विधीयमानानाम् अव्ययीभावादिसंज्ञानां समाससंज्ञया सह समावेशः न स्यात्। इदं स्यात् इत्येवम् अर्थं प्राक् इति किञ्चित् प्रयत्नम् अधिकं करोति। यत्नाधिक्यात् अर्थाधिक्यम्। कोऽयमर्थः?
अधिकः अर्थः अधिकं प्रयोजनं किम् इति चेत् संज्ञासमावेशः। हा? केवलम् आङ् इति शब्देनापि सिद्ध्यति समासः इति सूत्रं तावत्, समासः इति संज्ञासूत्रं तावत् इतः परं कडाराः कर्मधारे इति सूत्रपर्यन्तं गच्छति, परन्तु मध्ये मध्ये तत्पुरुषः अव्ययीभावः द्वन्द्वः बहुव्रीहिः इति सर्वं विधीयते। तर्हि यत्र बहुव्रीहिः तत्र समासः न, यत्र तत्पुरुषः तत्र समासः न, यत्र द्वन्द्वः तत्र समासः न इति एवं स्यात्। किम् इष्यते? तत्पुरुषः यत्र अस्ति तत्र समासः इत्यपि स्यात्, इयमपि संज्ञा तत्र प्रविष्टा स्यात्। कथं साधयितुं शक्यते इति चेत् किञ्चित् प्रयत्नम् अधिकं कर्तव्यं। कोऽयं प्रयत्नः इति चेत् आक् इति शब्दस्य स्थाने प्राक् इति शब्दस्य प्रयोगः। प्राक् तावता किं साधितं? किञ्चित् प्रयत्नम् अधिकं कृतं। हम्म, प्रयत्नम् अधिकं कृतम् इति कारणेन यत्नाधिक्यात् अर्थाधिक्यम्, अर्थमत्र प्रयोजनं, प्रयोजनाधिक्यं साधयति सूत्रकारः। तेन यत्र यत्र अव्ययीभावादि संज्ञाः भवन्ति तत्र तत्र समासः इति इयमपि संज्ञा तत्र प्रविष्टा भवति। हम्म, भवतु। कडारात् प्राक् समासः इति अन्वयः। कडाराः कर्मधारे इति सूत्रात् प्राक् समासः इति अधिक्रियते। हम्म, सूत्रं सीतायाः पतिः सीतापतिः, सीतायाः पतिः सीतापतिः इति प्रयोगः। इदानीं षष्ठी इति सूत्रेण अत्र समासः क्रियते। षष्ठ्यन्तं सुबन्तं समर्थेन सुबन्तेन सह समस्यते, सः तत्पुरुष समासः च भवति, तत्पुरुषः च समासः च भवति इति अर्थः। हम्म, तत्पुरुष समासः इति उच्यते। तत्पुरुष समासः इत्युक्ते तत्पुरुषः च समासः च। इदं सूत्रं कडाराः कर्मधारे इति सूत्रात् प्राक् पठितम्, अतः प्रकृतसूत्रेण समाससंज्ञा क्रियते। तत्पुरुषसंज्ञायाः प्रयोजनम् अन्यत्, समाससंज्ञायाः प्रयोजनम् अन्यत्। समाससंज्ञायाः प्रयोजनं किम्? कृत्तद्धितसमासाश्च इति सूत्रेण सम्पूर्णस्य सीतापति इति शब्दस्य प्रातिपदिकसंज्ञा सिद्ध्यति। प्रातिपदिकसंज्ञायां सत्यां विभक्तीनां लोपः इत्यादिकं। प्रकृते सीतापति इत्यस्य प्रातिपदिकसंज्ञा ततः सुप् प्रत्यये सीतापतिः इति रूपं सिद्ध्यति। अवगतं वा?